कृष्णवर्णां तु वाराहिं मयि शस्तां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणीकरे खेटपात्रा वामे सुकरास्यं बजाम्यहं नमोऽस्तु देवी वाराहि जयकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवत प्रिये जयक्रोढास्तु वाराहि देवी त्वाञ्च नमाम्य जयवाराहि विश्वेशि मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वां अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमस्तम्भिनि स्तम्भे त्वां झुम्भे जुम्भि ते नमः रन्ध्रे रन्धिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाह्य वन्दे चित्तस्तम्भिनि ते नमः चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनि ते नमो नमः जगस्तम्भिनि वन्दे त्वं जिह्वावस्तम्भनकारिणि स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं शीघ्रं वश्यञ्च कुरुते योग्नि वाचात्मिक के नमः टा चतुष्टय रूपेत्वम शरणं सर्वदा भजे होमात्मिके फट रूपेण जया ध्यान के शिवे देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं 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 नमो नमः कि दुष्करं त्वयि मनोविश्यं गतायां किं दुर्लभं त्वयि विधानवदार्चितायां किं दुष्करं त्वयि प्रकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंशाम्